Namaste. In this video, I will explain the Advaita concept of Satta Traividyam, based on which the other concepts of Parinama and Vivarta and the difference between them can be explained. एतस्मिन् वीडियो मध्ये अहं सत्ता त्रैविध्यम् इति विषयं प्रति किञ्चित् उपपादनं करोमि। तदाधारेण विवर्तः नाम कः, परिणामः नाम कः इति अपि ज्ञातुं शक्यते। Satta Traividyam, Satta word is also same as Sattvam, Astitvam, Vartamanatvam, Vidyamanatvam, essentially representing existence, existence of something. It's Satta, or you can say the experienced existence. So in Advaita Vedanta, there are three types of Satta. Satta Traividyam asti, atra pashyatu, Paramarthiki, Vyavahariki, Pratibhasiki. Pratibhasiki, व्यावहारिकी पारमार्थिकी इति त्रिविधा सत्ता भवति। तयोर्मध्ये भेदः कः? पारमार्थिक पदार्थाः परमात्मा एकः एव। एकः परमात्मा अथवा शुद्ध ब्रह्म, शुद्ध चैतन्यं, तदेव पारमार्थिक पदार्थः। अन्यत् सर्वं यत् किञ्चिदस्ति तत् सर्वं मिथ्या एव। तत् मिथ्यायामपि द्विविधं भेदमस्ति, व्यावहारिकं प्रातिभासिकम् इति। व्यावहारिकपदार्थाः घटपटादयः, घटः, पटः, शरीरं, शिलाखण्डं वा, वृक्षः वा, फलं वा, पुष्पं वा, व्यजनं वा, किमपि भवतु, यत् वयं व्यावहारिकदशायाम् अस्माकं सामान्यव्यवहारे यत् प्रयोजनं कुर्मः अथवा पश्यामः, इन्द्रियैः गृह्णामः, किमपि भवतु, तत्सर्वं व्यावहारिकमेव। यत्र वयं ब्रह्म न पश्यामः तत्सर्वं व्यावहारिकमेव, व्यावहारिकपदार्थः। तर्हि प्रातिभासिकं नाम किं? व्हाट इज मेंट बाय प्रातिभासिक पदार्थ? यथा शुक्तिकायां रजतबुद्धिः, तत् वास्तव्येन व्यावहारिकदृष्ट्या अपि तत् नास्ति। इवन फ्रॉम अ व्यावहारिक पर्सपेक्टिव वी डोंट थिंक इट इज दैट, बट इट अपीयर्स टू बी दैट। कदाचन कश्चन व्यक्ति अंधकारे गत्वा गत्वा एकां रज्जुं पश्यति, तर्हि रज्जुं दृष्ट्वापि तत् रज्जुः न सर्पः इति तस्य भानं भवति। रज्जौ सर्पबुद्धिः जायते। He sees a person going in the dark. Because of the darkness, he is not able to see things very clearly. He suddenly sees a rope on the road, but he thinks that this rope is a snake. He sees a snake in the rope. Actually, it's a rope only, but he sees a snake there. वास्तव्येन तत्तु रज्जुरेव व्यावहारिकदृष्ट्या, किन्तु तत्र सर्पं सः पश्यति। तथैव शुक्तिका, शुक्तिका मीन्स एन ऑयस्टर शेल। शुक्तिकायां रजतबुद्धिः जायते। दूरात्, फ्रॉम अ डिस्टेंस, व्हेन यू सी एन ऑयस्टर शेल, लेट्स से यू आर वॉकिंग ऑन द बीच एंड फ्रॉम अ डिस्टेंस देयर इज एन ऑयस्टर शेल, शुक्तिका दृश्यते। तर्हि तत्र you see silver. It looks like silver from a distance because the sunlight is falling on it. तत्र सूर्यप्रकाशात्, सूर्यप्रकाशस्य प्रतिबिम्बात् तत् रजतम् इव भाति। रजतबुद्धिः जायते शुक्तिकायाम्. So this actually it's a shuktika only, but you see rajatam in that and you think it is rajatam. Similarly, marusthalam. Marusthale यदि वयं गमनं गच्छन् स्मः तदानीं कुत्र मार्गे वा कुत्रापि जलमस्ति इति दृश्यते। वास्तव्येन तत्र जलं नास्ति, तत्तु निर्जलस्थलमेव, तत्र जलमेव नास्ति। तथापि निर्जलत्वे सत्यपि अस्माकं तत्र जलं दृश्यते। तर्हि तदपि मृगमरीचिका इति कथ्यते, मिराज। इन इंग्लिश वी से इट्स अ मिराज। तथैव स्वप्ने अपि यदा स्वपीमः तदानीं स्वप्नं भवति, स्वप्नः भवति। तस्मिन् स्वप्ने वयम् अहं राजा, अहं किञ्चित् धनी इत्यादि अस्माकं भानं भवति। वास्तव्येन वयं राजा न स्मः, किन्तु तत्र राजा इव भानं भवति किञ्चित् कालं। तत् स्वप्ने यत् यत् दृश्यते तत् सर्वं प्रातिभासिकपदार्थः एव। एवं पारमार्थिकपदार्थः केवलं एकः एव। तत् एकः पदार्थः परमात्मा इति कथ्यते, शुद्ध चैतन्यं वा ब्रह्म वा।
व्यावहारिकपदार्थाः बहवः दृश्यन्ते, घटः पटः शरीरं। तथैव प्रातिभासिकपदार्थाः अपि, यत् व्यावहारिकत्वेन अपि तत्र वास्तव्यं नास्ति, किन्तु अस्माकं तद्विषये भानं भवति, तस्य प्रतीतिः भवति। यथा शक्तिकायां रजतबुद्धिः वा, रज्जौ सर्पबुद्धिः वा, निर्जलत्वस्थाने जलत्व प्रतीतिः वा, तत्सर्वं तु प्रातिभासिकसत्ता, तेषां सर्वेषां प्रातिभासिकसत्ता एव अस्ति, न तु व्यावहारिकसत्ता अपि तेषां भवति। इदानीम् एतत् पुरस्कृत्य वयं तेषां सत्त्वानां मध्ये, यथा पारमार्थिकसत्त्वं, व्यावहारिकसत्त्वम् अथवा प्रातिभासिकसत्त्वम्, एतेषां सत्त्वानां मध्ये भेदः कः इति टेक्निकल डिफरेंस विशेषतया विद्वद्भाषायां पश्यामः। पारमार्थिकसत्त्वं कालत्रय अबाध्यत्वम् इति कथ्यते। यथा परमात्मनः सत्ता कालत्रये अबाधिता भवति। किमपि भवतु, काले गच्छति सते अपि परमात्मा इति प्रतीतिः, यस्य परमात्मा अहं ब्रह्म इति यस्य साक्षात्कारः अस्ति, यस्य अपरोक्षज्ञानमस्ति, तस्य तु कदापि तत् अपरोक्षज्ञानं नश्यति न, तस्य नाशः कदापि न भवति, तस्य कृते कापि बाधा कदापि न भवति। यत् किमपि कश्चन वदतु, यत् किमपि सः शृणोतु, तस्य अहं ब्रह्म अहं शुद्धचैतन्यम् इति पारमार्थिकसत्तादशायां नित्यम् अबाध्यत्वं भवति। तु कालत्रय अबाध्या सत्ता। व्यावहारिकसत्त्वं नाम किं? व्यावहारिकसत्त्वं नाम एतत् विद्वद्भाषायां ब्रह्म प्रमातिरिक्त प्रमा अबाध्यत्वम्। यथा घटप्रतीतेः ब्रह्म प्रमा नाम किम्? अहं ब्रह्म इति ज्ञानं, तदेव ब्रह्म प्रमा। ब्रह्म प्रमा तद् अतिरिक्त प्रमा। अतिरिक्त प्रमा नाम एतत् ब्रह्म न, एतत् तु व्यजनम्, एतत् घटः, एषः घटः, एषः पटः, एतत् वृक्षः, एतत् पुष्पम् इति या प्रतीतिः भवति, तत्र ब्रह्म प्रमा नास्ति। एतत् अन्यत्, ब्रह्म विहाय अन्यत्, ब्रह्मातिरिक्तं। तत्तु ब्रह्मातिरिक्तप्रमया अबाध्यत्वम्। यत्र अहं पुष्पमिति पश्यामि, तत्र ब्रह्मातिरिक्तप्रमा एव भवति खलु, तत्तु पुष्पमिव एव भासते, तत्तु ब्रह्म इति न भासते। एवं ब्रह्म प्रमातिरिक्तप्रमया अबाध्यत्वम् यस्य अस्ति, तत्तु व्यावहारिकसत्ता। तत्र व्यावहारिकपदार्थः, तत्र व्यावहारिकी सत्ता अस्ति इति कथ्यते। पुनः प्रातिभासिकसत्त्वं नाम किम्? प्रातिभासिकसत्त्वम् एवं वर्ण्यते, ब्रह्म प्रमातिरिक्तप्रमा बाध्यत्वम्। अर्थात् यथा रज्जौ सर्पबुद्धिः जायते, तत्र सः सर्पः इति भीत्वा दूरं गच्छति, किन्तु किञ्चित् कालानन्तरमेव अन्यत् कश्चन व्यक्ति तत्र आगच्छति, आगत्वा तत्र आगत्य तं वदति, ओहो, अयं तु सर्पः न, रज्जुरेव। तदनन्तरं सः तत्र रज्जुमेव पश्यति। अत्र किं जातम्? सो ब्रह्म प्रमातिरिक्तप्रमा बाध्यत्वं। ब्रह्म प्रमा अतिरिक्तप्रमा का? एषा रज्जुरेव इति ज्ञानं, व्यावहारिकज्ञानं। तत् व्यावहारिकज्ञानेन तस्य सर्पत्वभानं, एषः सर्पः इति भानं, तस्य नाशः जातम्। एवं प्रातिभासिकसत्त्वं नाम ब्रह्म प्रमातिरिक्तप्रमा बाध्यत्वम्। In contrast to व्यावहारिकसत्त्वं ब्रह्म प्रमातिरिक्तप्रमा अबाध्यत्वम्। तथैव मृगमरीचिकायामपि यदा निर्जलत्वस्थाने जलप्रतीतिः भवति, अथवा वृक्षस्थाने स्थाणुः, अयं वृक्षः इति न, किन्तु अयं स्थाणुः कश्चन इति यदा भानं भवति, तत्सर्वं व्यावहारिकज्ञानेन नश्यति तत् भानम्। अतः ब्रह्म प्रमातिरिक्तप्रमा या व्यावहारिकी प्रमा अस्ति, तया प्रमया
यत् बाध्यते तदेव प्रातिभासिकसत्त्वं, तदेव प्रातिभासिकसत्त्वम् इति उच्यते. So we have seen the technical definitions of these three terms: Paramarthika Sattvam, Vyavaharika Sattvam, and Pratibhasika Sattvam. Now, using these, the concepts of Vivarta and Parinama. Parinamaha iti kim, Parinamaha iti kaha, Vivartaha iti kaha, Etayor madhye bhedaha. Using these three sattva, the concept of these three sattva, satta traividyam, this is established in Advaita. So we will now look at Upadanam, Parinamyupadanam, Vivartopadanam. There are two types of Upadanam, Upadana Karanam in Advaita Vedanta. We make this statement, Advaitavadis make this statement, Maya Jagat Prati Parinamyupadanam, Brahma Athava Ishvaraha, Vivartopadanam, Jagat Prati Vivarta Upadanam. Maya Jagadakarena Parinamate, Ishvaraha Jagadakarena Vivartate. अथवा ब्रह्म जगदाकारेण विवर्तते. माया जगदाकारेण अथवा जगद्रूपेण, माया जगद्रूपेण परिणमते, ईश्वरः जगद्रूपेण विवर्तते. So there is a difference between the two. So let's see technically how they are different. Parinama. Parinama namakah is described like this. Svopadana satta samasatta sati karyatvam. Yatha mayayaha sakashat jagatah. यथा मायायाः जगतः परिणामत्वम् अथवा कार्यत्वं, जगत् तु कार्यं भवति, माया कारणं. माया जगद्रूपेण परिणमते. Maya becomes jagat. Maya transforms into jagat. That's the meaning. So parinamaha is a kind of transformation. Vivarta also is a transformation. We'll come to the difference between the two. So the technical difference is described like this. Svopadana satta samasatta sati karyatvam. Swa upadana satta, swopadana satta, swa upadana satta. Swa iti atra jagat. For jagat, swa upadanam. Swa upadanam is what? Maya. In this example, it is Maya. Okay, so to understand this, let's take the transformations of dugdham becoming dadi. Dugdham dadhnakarena parinamate. Dugdham dadi bhavati. Similarly, mrit becomes ghataha. Mrit is mud, ghataha means pot. Mrit becomes ghataha. Similarly, tantuhu. Tantuhu patakarena parinamate. Tantuhu is the cause of pata, karana. Atra karya karana bhavaha drishyate khalu. Dugdham is the karanam, dadi is the karyam, mrit is the karanam, ghataha is the karyam, tantuhu karanam, pataha karyam. Atra sarvatra karyasya upadanam kim? Karanam. Pashyatu swopadanam. Dadhnaha upadanam kim? Dugdham. Dadhnaha upadana karanam dugdham. Swopadanasya satta ka? Vyavahariki satta. Dadhnaha satta ka? Sa api vyavahariki satta eva. Tayoho sattaya sattayoho madhye. Tayoho sattayoho madhye vedaha nasti. Samana satta. Dugdasya satta vyavahariki satta tat karanam. Dadhnaha karyasya satta saapi vyavahariki satta eva samasattakatvam bhavati. Etadeva swopadana satta samasattakatve sati karyatvam. Dadhnaha karyatvam yat karyatvam dadhni bhavati tat karyatvam samasattakatvam tat karyatvasya samasattakatvam bhavati. Kena saha samasattakatvam? Tasya karanasya sattayaha saha sattaya saha. तस्य कारणस्य सत्ता का व्यावहारिकी सत्ता, तया सत्तया सह दद्नः सत्तायाः अपि समसत्ताकत्वं भवति. एवं स्वोपादान सत्ता समसत्ताकत्वे प्रति कार्यत्वं. To explain in simple words in English, the upadana karanam and the karyam both have the same satta in the transformation. When parinama happens, the satta of the two remain the same. So the karanam has Vyavahariki satta in this example, and the karyam also has Vyavahariki satta. So we can see in the other examples also, like mrit becoming ghataha. Mridaha satta Vyavahariki satta, ghatasya satta api Vyavahariki satta. Evam samasattakatvam bhavati. Tantuhu satta Vyavahariki satta, patasya satta api Vyavahariki satta eva, evam samasattakatvam asti tatra. Evam parinamaha.
सोपादानसत्ता समसत्ताकत्वे सति कार्यत्वं परिणामस्य लक्षणम् इति उच्यते। अनन्तरं वयं विवर्तः कः इति, विवर्तपरिणामयोर्भेदः कः तदवगन्तुम् एतद्वाक्यम् उच्यते। स्वोपादानसत्ता विषमसत्ताकत्वे सति कार्यत्वं, तत्र समसत्ताकत्वे आसीत्, अत्र विषमसत्ताकत्वे, स्वोपादानसत्त्वा विषमसत्ताकत्वे सति कार्यत्वं, यथा ब्रह्मणः अथवा ईश्वरस्य सकाशात् जगतः। So before we go to Brahma and Jagat, we'll look at the other normal mundane examples. Rajjuhu sarpaha. Rajjuhu sarpaha bhavati tasya manasi. सः रज्जुं दृष्ट्वा सर्पः इति वक्ति। तत्र रज्जोः सत्ता का? रज्जोः सत्ता व्यावहारिकी सत्ता, सर्पस्य सत्ता तु व्यावहारिकी न, प्रातिभासिकी सत्ता। एवमेव शुक्तिका, शुक्तिकायाः सत्ता का? व्यावहारिकी सत्ता। रजतस्य सत्ता का? प्रातिभासिकी सत्ता। निर्जलस्थानं, निर्जलस्य स्थानस्य अथवा निर्जलत्वस्य सत्ता का? निर्जलत्वस्य सत्ता व्यावहारिकी सत्ता। मृगतृष्णिका, मृगतृष्णिकायाः सत्ता का? प्रातिभासिकी सत्ता। एतेषु उदाहरणेषु सर्वत्र सत्ता या कारणस्य सत्ता आसीत् तेन सह कार्यस्य सत्तायाः समसत्ताकत्वं नास्ति, विषमसत्ताकत्वमेव अस्ति। विषमसत्ताकत्वं, विषमसत्ता means a different satta. It is not the same, it is different, it bhinnaha, bhinna satta. So vishama satta. So the satta of the two, the karya and the karana, are not matching. कारणस्य या सत्ता, कार्यस्य या सत्ता, तयोर्मध्ये भेदः भवति। तर्हि स्वोपादानसत्ता विषमसत्ताकत्वे सति कार्यत्वं कस्य भवति? यत्र विवर्तः भवति, विवर्तेन यत् कार्यं जायते, उत्पद्यते, तस्य कार्यस्य कार्यत्वम् एवं भवति। स्वोपादानसत्ता विषमसत्ताकत्वे सति कार्यत्वं तस्य लक्षणम्। एवं विवर्तस्य लक्षणं स्वोपादानसत्ता विषमसत्ताकत्वे सति कार्यत्वं, यथा ब्रह्मणः ईश्वरस्य सकाशात् जगतः। ब्रह्म यदा जगत् भवति तत्र तु तत् ब्रह्म एव जगदिति भासते। अस्माकम् अविद्यावशतः अथवा मायावशतः जगत् इति भासते। तत्र जगतः सत्ता का? व्यावहारिकी सत्ता। ब्रह्मणः सत्ता तु पारमार्थिकी सत्ता। तयोर्मध्ये, सत्तायाः मध्ये भेदः भवति, विषमसत्ताकत्वं भवति। तत्र ब्रह्मणः सत्ता पारमार्थिकी सत्ता, जगतः सत्ता व्यावहारिकी सत्ता। एवं ब्रह्मणः सत्ता जगतः सत्ता, ब्रह्मसत्ता जगत् सत्ता, तयोर्मध्ये विषमत्वं भवति इति कृत्वा अत्र विवर्तः इति उच्यते। तर्हि तदेव पश्यतु, मायायाः, यदा माया जगद्रूपेण परिणमते, मायायाः सत्ता व्यावहारिकी सत्ता, जगतः सत्ता व्यावहारिकी सत्ता, तयोर्मध्ये भेदः नास्ति। तयोः सत्तयोर्मध्ये भेदः नास्ति। एवं माया जगद्रूपेण परिणमते, तत्र परिणामः एव विवर्तः न, अत्र तु विवर्तः परिणामः न। सो एवं विवर्तपरिणामयोर्मध्ये कः भेदः अस्ति इति अस्माकम् इदानीम् अवगतम्। तत्र एकः अन्यः विशेषः अपि उच्यते। परिणामं यदा भवति, परिणामे स्वस्वरूपं परित्यज्य अन्यत् स्वरूपं गृहीत्वा रूपान्तरं प्राप्नोति। यत् कारणमस्ति तत् कारणं स्वस्वरूपं परित्यज्य एव अन्यत् स्वरूपं गृह्णाति। तत् अन्यत् स्वरूपग्रहणे रूपान्तरं प्राप्नोति, अन्यत् रूपं प्राप्नोति। That is the karana, it gives up its own swarupa, like dadi. Dugdham becomes dadi. So dugdham is a different thing, dadi is a different thing. Milk and curd are not the same. So they are two different items. Similarly, mud, just mud and ghata, a pot, they are two different things. Similarly, tantu. So when we look at a pata, for example, a piece of cloth, we don't say this is tantu. We say it is pata. We don't actually see the tantu at all. We only see the pata. So the tantu is karanam. Karanatvena tatra sthitah bhavati pate. किन्तु तन्तुं न पश्यामः, पटमेव पश्यामः। पटः अस्ति तत्र, इदानीं तन्तु नास्ति। तत् सो वि से दट् स्वस्वरूपं परित्यज्य
Tantu has given up its own tantuness and now has become pata. So patam anyat swarupam prapnoti. Similarly, Maya, when Maya becomes Jagat, Maya swaswarupam parityajya jagadakarena parinamate, Jagat swarupam prapnoti. Jagat. Kintu vivartah yada bhavati tadrisham na. तत्र पश्यतु स्वस्वरूपं परित्यागं विनैव स्वस्वरूप परित्याग विना एव तस्मिन्नेव स्वरूपे स्थित्वा रूपान्तरं प्राप्नोति। यथा रज्जुः सर्पाकारेण विवर्तते, कथं रज्जुः सर्पं न भवति, कदापि रज्जुः रज्जुरेव, सदा रज्जुरेव अस्ति, किन्तु यः पश्यति रज्जुं सः एषः सर्पः इति चिन्तयति, तस्य चिन्तने एव, तस्य भानमेव। तर्हि तत्र स्वस्वरूपपरित्यागः नास्ति, रज्जोः स्वस्वरूपपरित्यागः नास्ति, तथैव शुक्तिकायाः स्वस्वरूपपरित्यागः नास्ति एव। शुक्तिका तु शुक्तिका एव अस्ति, किन्तु तत्र व्यक्तिः यां शुक्तिकां पश्यति सः चिन्तयति एतद् रजतमिति। तर्हि स्वस्वरूपपरित्यागं विनैव शुक्तिका रजतम् अभवत्, तत्र परिणामः नास्ति, शुक्तिकायाः परिणामः नास्ति, विवर्तः एव। एवं विषमता, विषमता सत्तायाः यत् यत् तदेव तत्र परिणामः न विवर्तः इति कथ्यते। स्वस्वरूपपरित्यागं विनैव तस्मिन्नेव स्वरूपे स्थित्वा रूपान्तरं यदा प्राप्नोति, यथा ईश्वरः ब्रह्म जगदाकारेण विवर्तते, तस्य अर्थः कः? तत्र ब्रह्मैव, सर्वत्र ब्रह्मैव अस्ति, ब्रह्म विहाय अन्यत् किञ्चिदपि नास्ति, किन्तु अविद्यावशात् वा मायावशात् वा अस्माकं जगत् इति भाति। तर्हि विवर्तः, स्वस्वरूपं परित्याग विना एव ब्रह्म जगत् आकारेण भाति। एवं तयोर्मध्ये भेदः। एवं परिणामविवर्तयोर्मध्ये वास्तविकतया अद्वैतवेदान्ते भेदः भवति, तु एकः एव न इति इत्येवम् उक्त्वा अहं विरमामि। सभायां प्रति नमस्काराः, धन्यवादाः।